श्री विष्णु दिव्य सहस्रनाम स्तोत्रम, श्री तुलसीदलार्चनम। ओम श्री परमात्मे नमः। शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। विष्णुवे नमः, प्रविष्णुवे नमः। ओम नमो नारायणाय, ओम नमो भगवते वासुदेवाय। ओम विश्वं विष्णु वषट्कारो भूत भव्य भवत प्रभुः भूतकृत भूतभृत भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थाणो भूतानिर्द्रव्यः समूहो भावनो भर्ता प्रभुः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महासुनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेय ऋषिकेशः पद्मनाभमर प्रभुः विश्वकर्मा मनुसृष्टा स्तविष्ठस्तविरोधवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रदर्तनः प्रभुश्चित्कुब्धं पवित्रं मङ्गलं परम् ईशानः प्राणः प्राणशिष्टशिष्टचाप्तिः गर्भः भूगर्भो माधवं सूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वजिताभ्याभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिष्ठितः विशाखिमे आत्मा शरीरस्थितः वसुरसुम्ना सत्य समाता समिता समा अमोघा पुंडरीकाक्ष विश्वकर्मा विशाखतिः विद्रोभविश्रा विश्वः अमितः शाश्वतस्थानुरो महात्मा सर्वगः सर्वविद्धानो वीक्षसेन वेदो वेद व्यङ्गो वेदाङ्गो वेद वेदकविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः ताक्तः चतुरात्मा चतुर्भुजः राजेश्वरो भोजनं भोक्ता सजनिर्जातः अनुभो विजयो जेता विश्वनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुमोघः अजिन्द्रसङ्ग्रहः सर्वोत्तात्मा निमो नमः वेद्यो वेदस्ता योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्सवो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्वितीयः अनिदेशेव श्रीमान् मे आत्मा महाद्वितीयः महेश्वर सोमयि भर्ता श्रीनिवासस्तां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दां पतिः अमरीचिर्दम्नो हंसः स्मरणा भुजगोत्तमः हिरण्यनाभः प्राप्तिः अमृतिः सर्वदिक्सिंहः सन्धाता सन्धिमास्तर अजो दुर्मर्षणः शास्ता विशुद्धात्मा सुरारिः गुरु गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषसर्वी वासस्थिर्दार्थिः स्मरणः ससमुदा विषात्मा ससाक्षर ससपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्धको वन्द्रन्दो धरणीधरः सुप्रसादः प्रसन्नात्मा विशुद्ध सत्कर्ता सत्य साधु जन्म नारायणो नरः संख्यो प्रमेयात्मा शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिदा सिद्धि साधना विषाय विश्वो विष्णु विश्वरो विश्वोदरः वर्धनो वर्धमानश्च वियुक्तः सागरः सुब्रतो आग्नि महेन्द्रो वसुः नैकरूपो बृहद्रूपः शुक्लविष्टः प्रकाशनः ओजस्तेजो धरः प्रकाशात्मा प्रतापनः हितस्पृष्टाक्षो मन्तश्चन्द्रांशुभास्करद्युतिः अमितांशुद्भवो भानु शशिबिन्दु सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभवनाथः पवनवानो नरः कामः कामकृतान्तः कामः कामकृतः प्रभुः युगादिकृद्युगावतो नमयो महाशना अतिशयोक्तरूपश्च सहस्रानन्तचित् इष्टो विशिष्ट शिष्टेष्टः शिखण्डी नवशोषः क्रोधा क्रोधकृत्कर्ता विषभानुमहिधरः अष्टः कृतः प्राणः प्रान्दो वासवाञ्जः अपानुधिष्ठानः प्रणवतः स्कन्दस्कन्धवधुवधुवै वाहनः वासुदेवः कृपानुराज्यः पुरन्दरः अशोकस्थानस्सारः शूरशौरीश्वरः अनुकूलस्तावतः पद्मपद्मवीक्षणः पद्मनाभविदाक्षः पद्मशैरवित् मर्दिरुद्धवृद्धात्मा माक्षो घट्टध्वजः अतला सर्वं हरिहरिः सर्वलक्षण लक्षण लक्ष्मणः समितिञ्जयः विक्षरोहितो मार्गो हेतु दामोदरः सह महीधरो महाभागो वेगवान्ताशनः उद्घोषो देवः शतर्पः परमेश्वरः करणं कारणं कर्ता विकर्ता कर्णो गुहः व्यवसाय व्यवस्थानः संस्थानः स्थानबोधुवः परतिः परमः स्पष्टः सुष्टः पुष्टः प्रेक्षणः रामो विरामो विजयो मार्गो नयो नयो नयः वीरः शक्तिं शेषो धर्मधर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणः गर्भः रणगर्भशत्रुघ्नो व्याप्तवायुर्भुक्षिणः ऋतुसुदर्शनः कालः परमेष्टि प्रग्रह उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजं व्यम् अर्थोऽनर्थो महाकोशो महाभोगो महाधन अनिर्विण्णस्तविष्टो भूधर्मयुगो महामखः नक्षत्रनेमि नक्षत्री क्षमक्षामस्तमेहन यज्ञं यमय च क्रतुसत्रं सतां गतिः विस्तारस्थावरस्थाणुः प्रमाणं बीजं व्यम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूधर्मरूपो महामखः नक्षत्रनेमि नक्षत्री क्षमक्षामसमेहनः यज्ञं यमय च क्रतुस्तत्रं सतां गतिः यज्ञं जोमय शक्तिस्तां गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञानमुत्तमं श्रुतः मुखः सूक्ष्मः सुकोशः सुकृतः सुहित मनोहरो जित्क्रोधो वीरबाहुधारणः स्वाप्नः सोषो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भोधनेश्वरः धर्मगुप्त धर्मी सत्सक्षरम् अक्षरम् अविज्ञाता सहस्रांशुर्विधाता लक्षणः कवस्य नेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभिद्गुरुः उत्तरो गोप्तिर्गोप्ता ज्ञानगम्यः प्रार्थना शैरभूद्भोक्ता भूरि दक्षिणः सोम सोमः पूजित पुरुषोत्तमः विनियोजय सत्सन्धो दाशः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दं विक्रमः अम्भो निरन्तरात्मा महोदितिशिवन्तकः अजो महाराज। धरणीधरः स्वाभाविक जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षि कपिलाचार्य कृतज्ञो निर्मिततिः तिबतस्य महासंघान्तकृत् महावराहो गोविन्दः सुषेण कनकाङ्गदी गुह्यगभीरो गन्धो गुप्तचक्रराधरः हरिदासाङ्गुष्टः कृष्णो निरसङ्कर्षणोचितः वनवाण्णो वृक्षः पुष्पराक्षो महावनः भगवान् मुखानन्दी वनमाली हलायुधः आदित्य ज्योतिरादित्य सहिष्णुगत सात्वतमः आदित्य ज्योतिरादित्य सशृंग सप्तमः सुधन्वाखंड परशुदारणोदरप्रदः सर्वदिग्वासो वाचक्तिरञ्जः सामनिर्वाणं वीर्चंश संन्यासकृत समाशान्तो निष्ठा शान्तिपरायणः शुभांग शान्ति दर्शशात्मदको लेश्यः गोहितो गोप्तिर्गोप्ता विश्वाक्षो विषप्रियः अनुवर्ती निवृत्तात्मा सुचेता शिवकिच्छुवः शिवसवक्षा शिवसः श्रीपति श्रीमताम्बरः श्रीलसीश श्रीनिवासः श्रीविष्णु श्रीभावनः श्रीधरः श्रीकरस्य श्रीमान्दोक्त्याश्रयः स्वक्षा सुन्दष्टानन्दो नन्दिज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्यश्चिन्न संशयः उदीर्णः सर्वतः चक्षुर्नीश शास्त्रभूषयो भूषणो भूतिर्शोकशोकनाशनः अर्चिष्मानः कुम्भो विशुत्मा आत्मा विशोधनः अनिरुद्धोक्तिरथः प्रद्युम्नं त्रिविक्रमः कालनेमियः वीरः शौर्यशूरजनेश्वरः त्रिलोकात्मक लोकेश्वर केशव केशिहा हरिः कामदेवः कामपालः कामिकान्तः अन्विष्वकुर्विष्णु विधनन्तधनञ्जयः ब्रह्मण्य ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्मविवर्धन ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मदेव ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा मोहर्गः महाकृतु महायज्वा महायज्ञो महावीरः सर्वस्तव स्तोतारणप्रियः पुनः पुण्यः पुनकीर्तिनाम्यः मनोज्वस्तीतरो वसुरेता वसुपदः वसुपदो वासुदेवो वसुपसुनाह्विः सद्गतिः सत्कृतिः सत्कृतिः सत्परायणः शूरसेन युश्रेष्ठः सन्निवासः श्रियामुनः भूतावासो वासुदेवः सर्वास्मि जीवनलः दर्पः दर्पदो दीप्तो दुर्धर्षापराजितः विष्णुमूर्तिर्महामूर्तिर्मूर्तिमूर्तिमान् अनेकमूर्तिरगत्ता शतमूर्तिष्टान्नः एकोनेकसवः किं तद्मनुत्तमं लोकबन्धुर्लोकनाथो माधवभक्तवत्सलः स्वर्णवर्णो हेमाङ्गो वरङ्गश्चन्दनाङ्गदी वीराविष्मशून्यो द्विधाशीरचलश्चल अमान्यमान् दोमान्यो लोकस्वामी त्रिलोकति सुमेधा धन्यः सत्यमेधा धराधरः तेजो विश्वधरः सर्वशस्त्रपिताम्बरः परग्रहो निग्रहो व्यग्रो नैकसङ्गो गदागजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्योश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्योदतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गः तन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्म कृतकर्म कृतागमः उद्भव सुन्दरः सुन्दरः रत्नाः सुलोचनः अर्कवासनशृङ्गी जयन्तसरलिञ्जयी सुवर्णबिन्दुरक्षोभ्यः सर्वागीश्वरेश्वरः महाहृदो महागतो महाभूतो महानिधिः मुदः कुन्दरः कुन्दः पर्जन्यपावनो नीलः अमितांशो मृत्पपुभः सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुतापनः निर्बोधो दुम्बरः चाणुरान्ध्रनिषूदनः सहसार्थी सब्जीवः सप्तैधा सप्तवाहनः अमूर्तिरन्धचिन्त्यो भयकृत भयनाशनः अणुर्विराट् शूलो गुणुर्गुणो महान् ऐतस्वास्य प्रागवंशवंशवर्धनः भारविक्तत्व योगी योगीश सर्वकामदः आश्रमः श्रवणः श्यामः सुपर्णो वायुवाहनः धनुधरो धनुर्वेदो दण्डदमितात्मः अपराजितः सर्वस्वहिंसानि सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः प्रायः प्रियाय प्रीतिवर्धनः विहाय सकतिर्ज्योतिः सुरुचिर्भुक् विहाय सकतिर्ज्योतिः सुरुचिर्भुक् रविर्लोचनः सूर्यः सविता रविलोचनः अनन्तो भोक्ता सुखदो नैकजोग्रजः अनिर्वणः सदामर्षि लोकाधिष्ठानमद्भुतः सना सनातनतमः कपिलः कपिलव्यः स्वस्तिः स्वस्ति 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 दक्षिणः अद्रौतः कुण्डली चक्री विक्रमविद्युच्चासनः दातिकः अक्षरः अक्रूरः पेशलो दक्षो दक्षिणश्रवणाम्बरः विद्योत्तमो वीरभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्या पुण्यदुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्तः अनन्तरूपो अनन्त श्रीजित् मणिव्यापः चतुरसो गुबीरात्मा विश्वव्याच्योदशः अनादिर्भूलक्ष्मी सुविरोजिताङ्गदः जन्म जन जन्मादि धर्मभीम पराक्रमः आधारनिर्योधाता पुष्पवासः त्यागरः सत्ताचारः प्राणः प्रमाणं प्राणनिलयः प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म जरातिकः गुरुवसस्सविस्तारः सविता प्रतामहः यज्ञ यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः पूर्वसस्सविस्तारः सविता प्रतामहः यज्ञं यज्ञपतिर्यज्वा यज्ञाङ्ग यज्ञवाहनः यज्ञभुजङ्गकृद्यङ्गी यज्ञसाधनः यज्ञान्तकृद्यङ्ग गुह्यमन्नमन्नाद एव च आत्मीयोनिः स्वयं जातो विखानः सामगायनः देवकीनन्दनः षष्ठपापनाशनः शङ्करविन्दनकी चक्री शाङ्गधन्वागदाधरः साङ्गपाणिरक्षोभ्यः सर्वप्राणायुधः सर्वप्राणायुधः सर्वप्राण। ओम नमः। ओम।